एकं मन्त्रं समाचक्ष्व देवलक्ष्मीविवर्धनम् प्रतिवेदं जगन्नाथ यादोगणनृपात्मजा श्रीसूक्तं प्रतिवेदञ्च ज्ञेयं लक्ष्मीविवर्धनम् अस्मिन् लोके परेवापि यथा कामं द्विजस्य तु प्रतिवेदं समाचक्ष्व श्रीसूक्तं पुष्टिवर्धनम् श्रीसूक्तस्य तथा कर्म सर्वधर्मभृताम्बरा हिरण्यवर्णां हरिणीं रुचः पञ्चदश द्विजा श्रीसूक्तं कथितं पुण्यं ऋग्वेदे पुष्टिवर्धनौ रथे अक्षेषु वाजेति चतस्रस्तु तथा रुचः श्रीसूक्तं तु यजुर्वेदे कथितं पुष्टिवर्धनौ यं तीयं तथा सामा सामवेदे प्रकीर्तितं श्रियं दातुर्मयि देहि प्रोक्तमाधर्वणे तथा श्रीसूक्तं योजपेद् भक्त्या तस्या लक्ष्मीर्विनश्यति जुहुयाज्ञश्च धर्मज्ञ हविषेण विशेषतः विशे श्रीसूक्तेन तु पद्मानां घृतानां भृगूत्तमा आयुतं होमयेद्यस्तु वह्नौ भक्तियुतो नरः पद्महस्ता च सा देवी तं नरं तु उपतिष्ठति दशायुतं तु पद्मानां जुहुयाजस्तथा जले नापैति तत्कुला लक्ष्मीः विष्णोर्वक्षगता तु बिल्वानां हुत्वा रामायुतं तथा बहु वित्तममाप्नोति स यामन्मनसेच्छति बिल्वानां लक्षो कुले लक्ष्मीमुपाश्रुते पद्मानामधबिल्वानां कोटिहोमं समाचरेत् श्रद्धानः समाप्नोति देवेन्द्रत्वमपि ध्रुवम् सम्पूज्य देवीं वरदां यथावत् पद्मैस्थितैर्वा कुसुमैस्तधान्यैः क्षीरेण दूपैः परमान्नभक्षैः लक्ष्मीमवाप्नोति विधानतश्च लक्ष्मीमवाप्नोति विधानतश्च इति श्रीविष्णुधर्मोत्तरे द्वितीयखण्डे मार्कण्डेय रामं प्रति पुष्करोपाख्याने श्रीसूक्तमाहात्म्यकथनं नाम अष्टविंशत्युत्तरशततमोऽध्यायः राममुवाच एकं मन्त्रं समाचक्ष्व देवलक्ष्मीविवर्धनं प्रतिवेदं जगन्नाथ यादोगणनृपात्मजा श्रीसूक्तं प्रतिवेदञ्च ज्ञेयं लक्ष्मीविवर्धनम् अस्मिन् लोके वापि यथा कामं द्विजस्य तु प्रतिवेदं समाचक्ष्व श्रीसूक्तं पुष्टिवर्धनं श्रीसूक्तस्य तथा कर्म सर्वधर्मभृताम्बरा हिरण्यवर्णां हरिणीं रुचः पञ्चदश श्रीसूक्तं कथितं पुण्यं ऋग्वेदे पुष्टिवर्धनौ दधे अक्षेषु वाजेति चतस्रस्तु तथा ऋचः श्रीसूक्तं तु यजुर्वेदे कथितं पुष्टिवर्धनौ सायं तियं तथा सामा सामवेदे प्रकीर्तितं श्रियं दातुर्मयि देहि प्रोक्तमाधर्वणे तथा श्रीसूक्तं योजपेद्भक्त्या तस्या लक्ष्मीर्विनश्यति जुहुयाव्यश्च धर्मज्ञा हविषेण विशेषतः श्रीसूक्तेन तु पद्मानां घृतात्तानां भृभूत्तमा आयुतं होमये वह्नौ भक्तियुतो नरः पद्महस्ता च सा देवी तं नरं तु उपतिष्ठति दशायुतं तु पद्मानां जुहुयाजस्तथा जले नापैति तत्कुला लक्ष्मीः विष्णोर्वक्षकता यधा तु बिल्वानां हुत्वा रामायुतं तथा बहु वित्तममाप्नोति स यामन्मनसेच्छति बिल्वानां लक्षहो मेन कुले लक्ष्मीमुपाश्रुते पद्मानामधबिल्वानां कोटिहोमं समाचरेत् श्रद्धानः समाप्नोति देवेन्द्रत्वमपि ध्रुवम् <laughs> सम्पूज्य देवीं वरदां यथावत् पद्मैस्थितैर्वा कुसुमैस्तधान्यैः क्षीरेण दूपैः परमान्नभक्षैः लक्ष्मीमवाप्नोति विधानतश्च लक्ष्मी मवाप्नोति विधानतश्च इति श्रीविष्णुधर्मोत्तरे द्वितीयखण्डे मार्कण्डेय वज्रसंवादे रामं प्रति पुष्करोपाख्याने श्रीसूक्तमाहात्म्यकधनं नाम अष्टविंशत्युत्तरशततमोऽध्यायः राम उवाच एकं मन्त्रं समाचक्ष्व देवलक्ष्मीविवर्धनं प्रतिवेदं जगन्नाथ यादोगणनृपात्मजा श्रीसूक्तं प्रतिवेदं च ज्ञेयं लक्ष्मीविवर्धनम् अस्मिन् लोके परेवापि यथा कामं द्विजस्यतु प्रतिवेदं समाचक्ष्व श्रीसूक्तं पुष्टिवर्धनं श्रीसूक्तस्य तथा कर्म सर्वधर्मभृताम्बरा हिरण्यवर्णां हरिणीं रुचः पञ्चदश द्विजा श्रीसूक्तं कथितं पुण्यं ऋग्वेदे पुष्टिवर्धनौ रथे अक्षेषु वाजेति चतस्रस्तु तथा श्रीसूक्तं तु यजुर्वेदे कथितं पुष्टिवर्धनम् श्रायं तीयं तथा सामा सामवेदे प्रकीर्तितं श्रियं दातुर्मयि देहि प्रोक्तमाधर्वणे तथा श्रीसूक्तं योजपेद् भक्त्या तस्या लक्ष्मीर्विनश्यति जुहुयाद्यश्च धर्मज्ञ हविषेण विशेषतः श्रीसूक्तेन तु पद्मानां घृतानां भृगूत्तमा आयुक्तं होमयेद्यस्तु वह्नौ भक्तियुतो नरः पद्महस्ता च सा देवी तं नरं तु उपतिष्ठति दशायुतं तु पद्मानां जुहुयाजस्तथा जले नापैति तत्कुला लक्ष्मीः विष्णोर्वक्षगता यधा तु बिल्मानां ुत्वा रामायुतं तथा बहु वित्तमवाप्नोति स यामन्मनसेच्छति बिल्वानां लक्षहो कुले लक्ष्मीमुपाश्रुते पद्मानामधबिल्वानां कोटिहोमं समाचरेत् श्रद्धानः समाप्नोति देवेन्द्रत्वमपि ध्रुवं सम्पूज्य देवीं वरदां यधावत् पद्मैस्थितैर्वा कुसुमैस्तधान्यैः क्षीरेण धूपैः परमान्नभक्षैः लक्ष्मीमवाप्नोति विधानतश्च लक्ष्मीमवाप्नोति विधानतश्च <tell> इति श्रीविष्णुधर्मोत्तरे द्वितीयखण्डे मार्कण्डेय रामं प्रति पुष्करोपाख्याने श्रीसूक्तमहात्म्यकथनं नाम अष्टविंशत्युत्तरशततमोऽध्यायः राममुवाच एकं मन्त्रं समाचक्ष्व देवलक्ष्मीविवर्धनं प्रतिवेदं जगन्नाथ यादोगणनृपात्मजा श्रीसूक्तं प्रतिवेदञ्च ज्ञेयं लक्ष्मीविवर्धनम् अस्मिन् लोके परेवापि यथा कामं विजस्यतु प्रतिवेदं समाचक्ष्व श्रीसूक्तं पुष्टिवर्धनं श्रीसूक्तस्य तथा कर्म सर्वधर्मभृतां वरा हिरण्यवर्णां हरिणीं रुचः पञ्चदश द्विजा श्रीसूक्तं कथितं पुण्यं ऋग्वेदे पुष्टिवर्धनौ रथे अक्षेषु वाजेति चतस्रस्तु तथा श्रीसूक्तं तु यजुर्वेदे कथितं पुष्टिवर्धनौ सायं तियं तथा सामा सामवेदे प्रकीर्तितं श्रियं दातुर्मयि देहि प्रोक्तमाधर्मणे तथा श्रीसूक्तं योजपेद् भक्त्या तस्या लक्ष्मीर्विनश्यति जुहुयाज्ञश्च धर्मज्ञा हविषेण विशेषतः स्त्रीसूक्तेन तु पद्मानां घृतानां भृगूत्तमा आयुतं होमये येऽस्तु वह्नौ भक्तियुतो नरः पद्महस्ता च सा देवी तं नरं तु दशायुतं तु पद्मानां जुहुयाजस्तथा जले नापैति तत्कुला विष्णोर्वक्षगता तु बिल्वानां हुत्वा रामायुतं तथा बहु वित्तमवाप्नोति स यामन्मनसेच्छति बिल्वानां लक्षो कुले लक्ष्मीमुपाश्रुते पद्मानां कोटिहोमं समाचरेत् श्रद्धानः समाप्नोति देवेन्द्रत्वमपि ध्रुवम् सम्पूज्य देवीं वरदां यथावत् पद्मैस्थितैर्वा कुसुमैस्तधान्यैः क्षीरेण दूपैः परमान्नभक्षैः लक्ष्मीमवाप्नोति विधानतश्च लक्ष्मीमवाप्नोति विधानतश्च इति श्रीविष्णुधर्मोत्तरे द्वितीयखण्डे मार्कण्डेय रामं प्रति पुष्करोपाख्याने श्रीसूक्तमाहात्म्यकथनं नाम अष्टविंशत्युत्तरशततमोऽध्यायः